श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। द्विरदशिखरिसीम्ना सद्भवान् पद्मयोनेः तुरगसवनवेद्यां श्यामलो भव्यवाहः कलशजलधि कन्या वल्लरी कल्पशाखी कलयतु कुशलं नः कोऽपि कारुण्यराशिः। द्विरदशिखरिसीम्ना सद्भवान् पद्मयोनेः तुरगसवनवेद्यां श्यामलो भव्यवाहः कलशजलधि कन्या वल्लरी कल्पशाखी कलयतु कुशलं नः कोऽपि कारुण्यराशिः। यस्यानुभावमधिगन्तुमशक्नुवन्तः मुह्यन्त्यभङ्गुरधियो मुनिसार्वभौमाः तस्यैव ते स्तुतिषु साहसमश्नुवानः क्षन्तव्य एष भवता करिशैलनाथ। जानन्ननादिविहितान् अपराधवर्गान् स्वामिन् भयात् किमपि वक्तुमहं न शक्तः अव्याजवत्सल तथापि निरङ्कुशं मां वात्सल्यमेव भवतो मुखरीकरोति। किं व्याहरामि वरदस्तुतये कथं वा कद्योतवत्प्रलघु सङ्कुचितप्रकाशः तन्मे समर्पय मतिं च सरस्वतीं च त्वामज्जसा स्तुतिपदैर्यदहं दिनोमि। मच्छक्तिमात्रगणने किमिहास्ति शक्यम् शक्येन वा तव करीश किमस्ति साध्यम् यद्यस्ति साधय मया तदपि त्वया वा किं वा भवेत् भवति किञ्चिदनीहमानि। स्तोत्रं मया विरचितं त्वदधीनवाचा त्वत्प्रीतये वरदयत्तदिदं न चित्रम् आवर्जयन्ति हृदयं खलु शिक्षकाणां मञ्जूनि पञ्जरशकुन्तविजल्पितानि। यं चक्षुषामविषयं हयमेधयज्वा द्रागीयसा सुचरितेन ददर्श वेदाः तं त्वां करीश करुणा परिणामतस्थे भूतानि हन्त निखिलानि निशामयन्ति। तत्तत्पदैरुपहितेऽपि तुरङ्गमेधे शक्रादयो वरदपूर्वमलब्धभागाः अत्यक्षिते मखपथौ त्वयि चक्षुषैव हैरण्यगर्भहविषां रसमन्वभूवन् सर्गस्थितिप्रलयविभ्रमनाटिकायां शैलूषवद्विविधवेषपरिग्रहं त्वां सम्भावयन्ति हृदयेन करीशधन्याः संसारवारिनिधि सन्तरणैकपोतम्। प्राप्तोदयेषु वरद त्वदनुप्रवेशात् पद्मासनादिषु शिवादिषु कञ्चुकेषु तन्मात्रदर्शनविलोभितशेमुषीकाः तादात्म्यमूढमतयो निपतन्त्यधीराः। मध्ये विरिञ्चि शिवयोर्विहितावतारः ख्यातोऽसि तत्समतया तदिदं न चित्रम् मायावशेन मकरादिशरीरिणं त्वां तानेव पश्यति करीश यदेष लोकः। ब्रह्मेति शङ्कर इतीन्द्र इति स्वराडिति आत्मेति सर्वमिति सर्वचराचरात्मन् हस्तीश सर्ववचसामवसानसीमां त्वां सर्वकारणमुशन्त्यनपायवाचक। आशादिपेषु गिरिशेषु चतुर्मुखेष्वपि अव्याहता विधिनिषेधमयि तवाज्ञा हस्तीश नित्यमनुपालनलङ्घनाभ्यां पुंसां शुभाशुभमयानि फलानि सूदे। त्रातापदि स्थितिपदं भरणं प्ररोहः छायाकरीश सरसानि फलानि च त्वं शाखागतत्रिदशबृन्दशकुन्तकानां किं नाम नासि महतां निगमद्रुमाणाम्। सामान्यबुद्धिजनकाश्च सदादिशब्दाः तत्त्वान्तरभ्रमकृतश्च शिवादिवाचः नारायणे त्वयि करीश वहन्त्यनन्यम् अन्वर्थवृत्तिपरिकल्पितमैककण्ठ्यम् सच्चिन्त्ययन्त्यखिलखेयविपक्षभूतम् शान्तोदितं शमवता हृदयेन धन्याः। नित्यं परं वरद सर्वगतं सुसूक्ष्मम् निष्पन्दनं धतुमयं भवतः स्वरूपम्
विश्वातिशायि सुखरूप यदात्मकस्त्वम् व्यक्तिम् करीश कथयन्ति तदात्मिकां ते येनादिरूपति मतिस्त्वदुपासकानाम् सा किं त्वमेव तव वेति वितर्कडोलाम् मोहान्धकारविनिवर्तन जागरूके दोषादिवापि निरवग्रहमेधमाने त्वत्तेजसि द्विरदशैलपते विमृष्टे श्लाघ्येत सन्तमसपर्वसहस्रबाणो रूढस्य चिन्मयतया हृदये करीश स्तम्भानुकारि परिणामविशेषभाजः स्थानेषु जाग्रति चतुष्वपि सत्त्ववन्तः शाखाविभागचतुरे तव चातुराज्ञे नागाचलेश निखिलोपनिषन्मनीषा मञ्जूषिकामरकथं परिचिन्वतां त्वाम् तन्वीहृति स्फुरति कापि शिखा मुनीनां सौदामनीव निभृता नवमेघगर्भा औदन्वते महसि सद्मनिभासमाने श्लाघ्ये च दिव्यसदने तमसः परस्मिन् अन्तःकळेवरमिदं सुशिरं सुसूक्ष्मं जातं करीश कथमादरणास्पदं ते बालाकृतेर्वटपलाशमितस्य यस्य ब्रह्माण्डमण्डलमभूदुदरैकदेशे तस्यैव तद्वरदहन्त कथं प्रभूतं वाराहमास्थितवतो वपुरद्भुतं ते भक्तस्य दानवशिशो परिपालनाय भद्रां नृसिंहकुहनामधिजग्मुषस्ते स्तम्भैकवर्जमधुनापि करीश नूनम् त्रैलोक्यमेतदखिलं नरसिंहगर्भम् रामञ्जगत्कपटवामनतामुपेतः त्रेधा करीश स भवान् निददे पदानि अद्यापि जन्तव इमे विमलेन यस्य पादोदकेन विधृतेन शिवा भवन्ति येनाचलप्रकृतिना रिपुसंक्षयार्ति वारां निधिं वरदपूर्वमलङ्घयस्त्वम् तं वीक्ष्य सेतुमधुनापि शरीरवन्तः सर्वे षडूर्मि बहुलं झलदिं तरन्ति इत्थं करीशदुरपङ्नवदिव्यभव्यरूपान्वितस्य विबुधादिविभूतिसाम्यात् केचिद्विचित्रचरितान् भवतोऽवतारन् सत्यान् दया परवशस्य विदन्ति सन्तः सौशील्यभावितधिया भवता कथञ्चित् सञ्चादितानपि गुणान् वरदत्वदीयान् प्रत्यक्ष्ययन्त्यविकलं तव सन्निकृष्टाः प्रत्युत्स्वशामिव पयोदवृतान् मयूखान् नित्यं करीशतिमिराविलदृष्टयोऽपि सिद्धाञ्जनेन भवतैव विभूषिताक्षाः पश्यन्त्युपर्युपरि सञ्चरतामदृश्यम् मायानिगूढमनपायमहानिधिं त्वाम् सद्यस्त्यजन्ति वरद त्वयि बद्धभावाः पैतामहादिषु पदेष्वपि भावबन्धम् कस्मै स्वदेतसुखसञ्चरणोत्सुकाय कारागृहे कनकशृङ्खलयापि बन्धः हस्तीशदुःखविषदिग्धफलानुबन्धिनी आब्रह्मकीटमपरागतसम्प्रयोगे दुष्कर्म सञ्जयवशाद्दुरतिक्रमेण प्रत्यस्त्रमञ्जलिरसौ तव निग्रहास्रे त्वद्भक्तिपोतमवलम्बितुमक्षमाणां पारं परं वरदगन्तुमनीश्वराणां स्वैरं लिलङ्घयिषतां भववारिराशिं त्वामेव गन्तुमसि सेतुरभङ्गुरस्त्वम् अश्रान्तसंस्मरणघर्मनिपीडितस्य भ्रान्तस्य मे वरदभोगमरीचिकासु जीवातुरस्तु निरवग्रहमेधमानः देवत्वदीयकरुणामृतदृष्टिपातः अन्तः प्रविश्य भगवन्नखिलस्य जन्तोः आसेदुषस्थव करीशभृशं दवीयान् सत्यं भवेयमधुनापि स एव भूयः स्वाभाविकी तव दया यदिनान्तरायः अज्ञातनिर्गममनागमवेदिनं माम् अन्धं न किञ्चिदवलम्बनमश्नुवानम् एतावतीं गमयितुः पदवीं दयाळोः शेषाद्वलेशनयनेक इवातिभारः
भूयोऽपि हन्त वसतिर्यदि मे भवित्री यां यासु दुर्विषः वृत्तिषु यातनासु सम्यग् भविष्यति ततः शरणागतानां संरक्षितेति बिरुदं वरद त्वदीयम् पर्याकुलं महति दुःखपयोनिधौ मां पश्यन् करीशयदि जोषमवस्थितस्त्वम् स्पारे क्षणेऽपि मिषति त्वयि निर्निमेषम् पारे करिष्यति दया तव दुर्निवारा किं वा करीशकृपणे मयि रक्षणीये धर्मादिबाह्यसहकारि गवेषणेन नन्वस्ति विश्वपरिपालनजागरूकः सङ्कल्प एव भवतो निपुणः सहायः निर्यन्त्रणं परिणमन्ति न यावदेते वीरन्द्रदुष्कृतभवादुरितप्ररोहाः तावन्न चेत्त्वमुपगच्छसि शार्ङ्गधन्वा शक्यं त्वयापि न निवारयितुं करीश यावन्न पश्यति निकामममर्षणो मां भ्रूभङ्गभीषणकराळमुखकृतान्तः तावत्पतन्तु मयि ते भगवन् दयाळोः उन्निद्रपद्मकलिका मधुरा कटाक्षाः सत्वं स एव रभसो भवदौपवाह्यः चक्रं तदेव शितधारमहं च पाल्यः साधारणे त्वयि करीश समस्तजन्तोः मातङ्गमानुषविधानविशेषहेतुः निर्वापयिष्यति कदा करिशैलधामन् दुर्वारकर्मपरिपाकमहादवाग्निम् प्राचीनदुःखमपि मे सुखयन्निवत्वत् पादारविन्दपरिचाररसप्रवाहः मुग्धस्वयं सुकृतदुष्कृतशृङ्खलाभ्याम् अर्चिर्मुखैरधिकृतैरतिवाहिताद्वा स्वच्छन्दकिङ्करथया भवतः करीश स्वाभाविकं प्रतिलभेय महाधिकारम् त्वं चेत् प्रसीदसि तवास्मि समीपतश्चेत् तय्यस्ति भक्तिरनगा करिशैलनाथ संसृज्यते यदि च दासजनस्त्वदीयः संसार एष भगवन्नपवर्ग एव आहूयमानमनपाय विभूतिकामैः आलोकलुप्तजगदान्त्यमनुस्मरेयम् आलोहितां शुकमनाकुलयेति जालम् हैरण्यगर्भहयमेधहविर्भुजं त्वाम् भूयो भूयः पुलकनिचितैरङ्गकैरेधमानाः स्थूलस्थूलान्नयनमुकुलैर्बिभ्रतो बाष्पबिन्दून् धन्या केचित् वरद भवतः संसदं भूषयन्तः स्वान्तैरन्तर्विनयनिभृतैर्स्वादयन्ते पदं ते वरद तव विलोकयन्ति धन्याः मरकतभूधरमातृकायमाणम् व्यपगतपरिकर्मवारवाणम् मृगमदपङ्कविशेषनीलमङ्गम् अनिवृतपरिरम्भैराहितामिन्दिरायाः कनकवलयमुद्रां कण्ठदेशे ददानः पणिपतिशयनीयादुत्थितस्त्वं प्रभाते वरद सततमन्तर्मानसं सन्निधेयाः तुरगविहगराजस्यन्दनान्दोलिकादिषु अधिकमधिकमन्यामात्मशोभां ददानम् अनवधिकविभूतिं हस्तिशैलेश्वरं त्वाम् अनुदिनमनिमेषैर्लोचनैर्निर्विशेयम् निरन्तरं निर्विशतस्त्वदीयम् अस्पृष्टचिन्तापदमाभिरूप्यम् सत्यं शपे वारणशैलनाथ वैकुण्ठवासेऽपि न मे विलासः व्यातन्वाना तरुणतुलसीधामभि स्वामभिख्याम् मातङ्गाद्रौ मरकतरुचिं पुष्णती मानसेनः भोगैश्वर्यप्रियसहचरैः कापि लक्ष्मीकटाक्षैः भूयः श्यामा भुवनजननी देवता सन्निधत्ताम् व्यातन्वाना तरुणतुलसीधामभि स्वामभिख्याम् मातङ्गाद्रौ मरकतरुचिं पुष्णती मानसेनः भोगैश्वर्यप्रियसहचरैः कापि लक्ष्मीकटाक्षैः भूयः श्यामा भुवनजननी देवता सन्निधत्ताम्
इति विहितमुदारं वेङ्कटेशेन भक्त्या श्रुतिसुभगमिदं यः स्तोत्रमङ्गीकरोति करिशिखरिविटङ्कस्थायिनः कल्पवृक्षात् भवति फलमशेषं तस्य हस्तापचेयम् इति विहितमुदारं वेङ्कटेशेन भक्त्या श्रुतिसुभगमिदं यः स्तोत्रमङ्गीकरोति करिशिखरिविटङ्कस्थायिनः कल्पवृक्षात् भवति फलमशेषं तस्य हस्तापचेयम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।